समाद्यन्त्वया सहस्कृतेन सहसा सहस्रता मन्यलिन्द्रो मन्यरेपासदेवो मन्यरहोता करुणो चेतवेद मन्यं विषयेकते मानुषेभ्यः वाहिनो मन्यो तपसा सुजोषाः अभेः मन्यो तपसस्तवैयां तपसा युजामिजहि शत्रूनो अमित्रः पुत्रः दस्युः च विश्वावसोऽन्याभरात्वन्नः तं हि मन्यो अभिभूतोद्योजा स्वयंभूर्भामो अभिमातिशाहः विश्वजर्षणिः सहुरुस्सः वान्नस्मास्वोज कृतनासु देहि अभागः सन्नवपरेतो अस्मितवक्त्रत्वात् विशस्य प्रचेतः तन्वाण्यो कृतर्त्यहेलाहं स्वाधनोर्फलदेयाय मेहि अयं देहस्मिनुपमे कृपान् कृते जेन सहुरे कोतयेदे त्वाय शत्रूनुनिभजस्मवेद ओजो मिमानो विमृदोऽन्तस्व सहस्रमण्यो अभिमातिमस्मै रुचन् मृणन् प्रमृणन् प्रेहि शत्रून् उग्रं ते पादो नन्वा रुद्रे वसि वसन्नयस एकजत्वम् एकोपभूनामसि मन्यवीडितो विषं युधये संसिसादि अकृत्तर्त्वया युजा वयं क्षिमन्तं घोषं विजायाय कुर्महे विजेश कृदिन्द्रैवानवभ्रवोऽस्माकं मन्यो अधिवा भवेह प्रियन्ते नाम सहुरे गुरुणेमसि विद्मातमुत्संयता बभूव आभूत्या सहजा भद्रसायकसहो विभर्ष्य विभूतमुत्तरम् प्रत्वानो मन्यो सह मेध्येति महाधनस्य पुरुहूतसंसृजि संसृष्टं धनमुभयं समाकृतमस्मभ्यं दत्तां वरुणश्च मन्यो भियं ददानः हृदयेषि शत्रवः पराजितासो अपनिलयन्ताम् धन्वनागाधन्वना चिञ्चयेम धन्वनास्तीव्राः समदो जयेम धनुष्शत्रून् नृपकामं कृणोति धन्वनाः सर्वाः प्रतिशो जयेम श्याम्राः पृथिवे शिवमन्तरिक्षं योर्नो देव्यभयन् अस्तु शिवादशप्रदिशमुधिशो नः सर्वतः शान्तिः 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 ॐ यो वेदां ब्रह्मणो वेदामृतेनावतां पुरीं तस्मै ब्रह्म च कीर्तिं प्रदां ततुः भागदे दैनैवैनं प्रणयति ब्राह्मणारिषेय उत्तरे ब्राह्मणो वै सर्वा देवताः सर्वाभिदेवैनं देवताभिरुद्धरति देवतीर्वै देवतास्ता सर्वा वेदविधि ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे दिवे नमस्कुर्यान्न श्रीलिङ्गीर्ते देवता एव देवता प्रीणाति पर्याप्यानन्तरायाय सर्वस्योमोतिरात्रमुत्तममहर्भवति सर्वस्याप्यै सर्वस्य जिज्ञे सर्वमेव तेनाप्नोति सर्वं जयति सतञ्जेव शरदो वर्तमान इत्यपि निगमो भवति शतमिति शतं दीर्घमायुर्महृदयेनावर्धयन्ति शतमेनमेव शतमात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः आयुक्ताग्नेहविषानुषानो घृतप्रदीको घृतयो निवेदे व्रतं वेत्त्वा मधुचारुकव्यं पितेव पुत्रमभिरक्षितादिवम् पश्यति पुत्रं पश्यति पौत्रं तत्प्रथया पशुभिर्मिथुनैर्चायते विदुषोऽग्ने गोत्रं जपति अभुजैन एवं वेद ॐ देवस्य गृहे गृहे देवस्य देवस्य गृहे गृहे मुनयोर्गृहे मुनयः मुनयोर्वसन्ति वसन्ति मनयोर्वसन्ति वसन्ति देवानां देवानां वसन्ति वसन्ति देवानां देवानां कवयः कवयो देवानां देवानां कवयः कवयः पार्थिवासः पार्थिवासः कवयः कवयः पार्थिवासः
देवासैति देवासः देवायिनं यनं देवायिनं मे सुमनस्य मानो दिवि सुमनस्य मानो दिवि देवादिवि दिवि देवा देवा वसवो देवा वसवो दीर्घं दीर्घमायुर्यायुः आदित्याय तेजो क्रमायुः सतमानं भवति सदायुः पुरुषस्तेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते। ओम संज्ञानं विज्ञानं प्रज्ञानं ज्ञानदविज्ञानदो संकल्पमानुपकल्पमानुक्तं क्लुप्तं श्रेयोऽसि आयुः सम्भूतं भूतं चन्द्रकेतप्रभान् नाभान् सम्भान् ज्योतिष्मागुस्तेजस्वानागुस्तपन्नभितपन्नो रोचनो रोचमानः शोभनः कल्याणः सतमानं भवति सदायुर्षेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते सुसमन्त्रार्थास्तु वेदोक्तमर्पणमस्तु आचन्द्रात्महंसास्तु गोत्रास्तु राजत्वकारे नगरके सर्वदा दिग्विजय सिद्धिरस्तु सदा सकल शुभ अवाप्ति सिद्धिरस्तु। అలాగే ఈరోజు మన శర్మ గారు ఎంతో అద్భుతమైన ఆశీర్వచనాలతో ఆశీర్వదించారు దంపతులిద్దరికి. చాలా థ్యాంక్స్ అండి. సృజన గారు, థ్యాంక్ యూ సో మచ్ అండి.